जी जय जय श्री राधे श्याम। भागवत धर्म दर्शन यूट्यूब चैनल में समस्त भगवत प्रेमियों को, विद्यार्थी जनों को एवं संत महापुरुषों को हार्दिक स्वागत करते हैं। हम लोग विष्णु सहस्त्र नाम स्तोत्रम पाठ करना सीख रहे हैं और अभी तक हम लोगों ने 5 भागों में 100 श्लोक तक सीख चुके हैं। अब हम लोग इस 6वें भाग में हम लोग आगे की ओर बढ़ेंगे। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब करिएगा और पुराने हैं तो वीडियो को शेयर भी करिएगा ताकि सबको इसका लाभ प्राप्त हो सके। और यदि किसी प्रकार से आप यदि आश्रम जीर्णोद्धार हेतु आश्रम के लिए सहयोग करना चाहें तो दिए हुए नंबर पर आप लोग संपर्क कर सकते हो अथवा यथाशक्ति सेवा राशि आप लोग भेजते रहिएगा, जिससे कि मुझे आश्रम का संचालन करने में भी दिक्कत ना हो और इस कार्य को भी आगे बढ़ा सकूं। तो आप लोग स्क्रीन में देखिएगा 101 श्लोक इस प्रकार से है। सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थस् न्यग्रोधोदुम्बरो स्वत्थस् नग्रोधोदुम्बरो स्वत्थस् हाँ, न्यग्रोधोदुम्बरो स्वत्थस् न्यग्रोधोदुम्बरो स्वत्थस् चाणूरान्ध्रनिषूदनः चारूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदनः चारूरान्ध्रनिषूदनः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थस् नग्रोधोदुम्बरो वत्थ। हाँ, यहाँ है ना थस आएगा दशा को, तो न्यग्रोधोदुम्बरोस् वत्थस् नग्रोधोदुम्बरोस्वत्थस् चाणूरान्ध्रनिषूदनः चारूरान्ध्रनिषूदनः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थस् नग्रोधोदुम्बरो स्वत्थस् न्यग्रोधोदुम्बरो स्वत्थस् नग्रोधोदुम्बरो स्वत्थस् चाणूरान्ध्रनिषूदनः चारूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदनः चारूरान्ध्रनिषूदनः। एक बार बोलना। सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थस् चारूरान्ध्रनिषूदनः। चाणू बोलिएगा, ठीक है। चारूरान्ध्रनिषूदनः। 102
जी। सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः सप्तैधा सप्तवाहनः सप्तैधा सप्तवाहनः सप्तैधा सप्तवाहनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो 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 भयकृत् भयनाशनः भयकृद् भयनाशनः भयकृत् भयनाशनः भयकृद् भयनाशनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृत् भयनाशनः अमूर्तिरनघोचिन्त्यो भयकृत् भयनाशनः। उसके बाद 103 देखिएगा। जी। अणुर्बृहत् कृशः स्थूलो अरुर्बृहत् कृशस्थूलो अणुर हो जाएगा ना, अणुर्बृहत् कृशः स्थूलो अरुर्बृहत् कृशः स्थूलो गुणभृन् निर्गुणो महान् गुणभृन् निर्गुणो महान् अणुर्बृहत् कृशः स्थूलो गुणभृन् निर्गुणो महान् अरुर्बृहत् कृशः स्थूलो गुणभिन् निर्गुणो महान् अधृतः स्वधृतः स्वास्यः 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 प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः अणुर्बृहत् कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः अरुर्बृहत् कृशः स्थूलो गुणभृन् निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः। आगे अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी भारभृत् कथितो योगी भारभृत् कथितो योगी
भारभृत् कथितो योगी योगी सः सर्वकामदः योगी सः सर्वकामदः भारभृत् कथितो योगी योगीशः भारभृत् सर्वकामदः भारभृत् कथितो योगी योगी सः सर्वकामदः। थोड़ा सा जुकाम हो गया था ना। भारभृत् कथितो योगी भारभृत् कथितो योगी योगी सः सर्वकामदः योगी सः सर्वकामदः। आश्रमः श्रमणः क्षामः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः। भारभृत् कथितो योगी योगीशः सर्वकामदः भारभृत् कथितो योगी योगी सः सर्वकामदः। आश्रमः श्रमणः क्षामः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः। इसके बाद पांचवा 105वां धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दंडो दमयिता दमः दंडो दमयिता दमः दंडो दमयिता दमः दंडो दमयिता दमः। अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः नियन्ता नियमो यमः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दंडो दमयिता दमः दंडो दमयिता दमः। अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः। बोलना धनुर्धरो धनुर्वेदो दंडो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। उसके बाद सत्ववान सात्विकः सत्यः सत्ववान् सात्विकः सत्यः सत्ववान सात्विकः सत्यः सत्ववान् सात्विकः सत्यः सत्यधर्मपरायणः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः। ओके थोड़ा विसर्ग को अर्ध भी कर सकते हो इसमें, ठीक है। प्रियार्होर्हः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः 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 प्रियार्होर्हः
होर ह प्रियकृत प्रीतिवर्धनः प्रियकृत प्रीतिवर्धनः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः प्रियकृत प्रीतिवर्धनः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः। उसके बाद 107वां श्लोक इस प्रकार से है। विहाय सगतिर्ज्योतिः विहाय सगतिर्ज्योतिः विहाय सगतिर्ज्योतिः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुक् विभुः सुरुचिर्हुतभुग् विभुः सुरुचिर्हुतभुक् विभुः सुरुचिर्हुतभुग् विभुः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुक् विभुः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः रविर्विरोचनः सूर्यः रविर्विरोचनः सूर्यः सविता रविलोचनः सविता रविलोचनः रविर्विरोचनः सूर्यः सविता रविलोचनः रविर्विरोचनः सूर्यः सविता रविलोचनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुक् विभुः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः रविर्विरोचनः सूर्यः सविता रविलोचनः। उसके बाद 8वां श्लोक इस प्रकार से। अनंतो हुतभुक् भोक्ता अनंतो हुतभुग् भोक्ता अनंतो हुतभुक् भोक्ता अनंतो हुतभुग् भोक्ता सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः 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 अनन्तो हुतभुक् भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः अनंतो हुतभुग् भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। उसके बाद 109वां श्लोक है। जी। सनातनतम
सनात् सनातनं तमः सनात् सनातनतमः सनात् सनातनं तमः सनात् सनातनतमः सनात् सनातनतमः कपिलः कपिरप्ययः कपिलः कपिरप्ययः कपिलः कपिरप्ययः कपिलः कपिरप्ययः सनात् सनातनतमः सनात् सनातनतमः कपिलः कपिरप्ययः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः सनात् सनातनतमः सनात् सनातनतमः कपिलः कपिरप्ययः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः। उसके बाद 110वां श्लोक इस प्रकार से है। आरौद्रः कुंडली चक्री आरौद्रः कुंडली चक्री विक्रम्योर्जितशासनः विक्रमयूर्जितशासनः आरौद्रः कुंडली चक्री विक्रम्योर्जितशासनः आरौद्रः कुंडली चक्री विक्रमयूर्जितशासनः शब्दातिगः शब्दसः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः शिशिरः सर्वरीकरः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः रौद्रः कुंडली चक्री विक्रम्यूर्जितशासनः आरौद्रः कुंडली चक्री विक्रमयूर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः। उसके बाद 111वां अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुण्यश्रवणकीर्तनः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उसके बाद उत्तारणो दुष्कृतिः
उत्तारणो उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्नाशनः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर् अनन्तरूपोऽनन्तश्रीर् जितमन्युर्भयापः चितमन्युर्भयापः अनंतो अनंतरूपो अनंत चलेगा अनंतरूपोऽनंत श्रीर तो अनंत रूपो रूपोऽनंत ठीक है। अनन्तरूपोऽनन्तश्रीर् अनंत रूपोऽनंत श्रीर तो अनंत श्रीर हो जाएगा वहाँ ठीक है। जी अनन्तरूपोऽनन्तश्रीर् जितमन्युर्भयापः जितमन्युर्भयापः अनन्तरूपोऽनन्तश्रीर् अनन्तरूपोऽनन्तश्रीर् जितमन्युर्भयापः जितमन्युर्भयापः चतुरस्रो गभीरात्मा चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः अनन्तरूपोऽनन्तश्रीर् अनन्तरूपोऽनन्तश्रीर् जितमन्युर्भयापः जितमन्युर्भयापः चतुरस्रो गभीरात्मा चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः उसके बाद अनादिर्भूर्भुवो लक्ष्मीः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः जननो जननो जनजन्मादिर् जननो जन जन्मादिर् भीमो भीमपराक्रमः
भीमो भीमपराक्रमः भीमो भीमपराक्रमः भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर् जननो जनजन्मादिर् भीमो भीमपराक्रमः भीमो भीमपराक्रमः बोलना एक बार। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः। उसके बाद 115वां श्लोक देखिएगा। आधार निलयो धाता आधार निलयो धाता पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः आधार निलयो धाता आधार निलयो धाता पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्राणदः प्रणवः प्रणः पणः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः आधार निलयो धाता पुष्पहासः प्रजागरः आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। उसके बाद प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्रमाणः प्राणनिलयः प्राणभृत् प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः जन्म मृत्यु जरातिगः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः
प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः। उसके बाद 117वां देखिएगा। भूर्भुवः स्वस्तरुस्तारः भूर्भुवः स्वस्तरुस्तारः भूर्भुवः स्वस्तरुस्तारः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः सविता प्रपितामहः सविता प्रपितामहः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञभाव यज्ञांगो यज्ञवाहनः यज्ञांगो यज्ञवाहनः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः। उसके बाद यज्ञभृत् यज्ञकृत यज्ञी यज्ञभृत् यज्ञकृत यज्ञी यज्ञभृत् यज्ञकृत यज्ञी आएगा, ठीक है। यज्ञभृत् यज्ञकृत यज्ञी, हाँ, क्योंकि ये आधा दो आएगा इसमें, तो जी। उसको भी तो हो जाएगा, तो फिर ये य बचेगा, यहाँ से य बचेगा, तो यज्ञभृत् यज्ञकृत यज्ञी। यज्ञी। अब ऐसे बोलोगे तो यज्ञभृत् हाँ। यज्ञकृत यज्ञी यज्ञभुक् यज्ञ साधनः यज्ञभुक् यज्ञ साधनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञ साधनः यज्ञभुक् यज्ञ साधनः यज्ञान्तकृत यज्ञगुह्य यज्ञान्तकृत यज्ञगुह्य यज्ञान्तकृत यज्ञगुह्य यज्ञान्तकृत यज्ञगुह्य यज्ञान्तकृत यज्ञगुह्य यज्ञान्तकृत यज्ञगुह्य हाँ, मन्नादयेव च मन्नाद एव च मन्नाद एव च मन्नाद एव च। यहाँ से ध्यान से देखो, है ना, यज्ञभृत यज्ञकृत यज्ञी यज्ञभृत यज्ञकृत यज्ञी। अब ऐसे बोलोगे तो यज्ञभ्री द्यज्ञ क्री द्यज्ञी, ऐसा आवाज आएगा, है ना। तो हम दो को अलग कर लेते हैं। हाँ, अलग कर लो, यज्ञभृत यज्ञकृत यज्ञी यज्ञभृत यज्ञकृत यज्ञी यज्ञभुक् यज्ञ साधनः यज्ञभुक् यज्ञ साधनः यज्ञान्तकृत यज्ञगुह्य
यज्ञांत कृत यज्ञ गुह्य मन्न मन्नाद एव च। मन्न मन्नाद एव च। उसके बाद आत्मयोनिः स्वयं जातो। आत्मयोनिः स्वयं स्वयं जातो। आत्मयोनिः स्वयं जातो। आत्मयोनिः स्वयं जातो। स्वयं जातो भी बोल सकते हो, ठीक है। आत्मयोनिः स्वयं जातो। यो वाला उच्चारण करना हाँ, होगा गुरुजी। यों भी कर सकते हो। आत्मयोनिः आत्मयोनिः स्वयं जातो। वैखानः सामगायनः। वैखानः सामगायनः। देवकीनन्दनः स्रष्टा। देवकीनन्दनः स्रष्टा। क्षितीशः पापनाशनः। क्षितीशः पापनाशनः। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। उसके बाद 120वां श्लोक है। शंख बृन्नंद की चक्री। शंख बृन्नंद की चक्री। शंख बृन्नंद की चक्री। शंख बृन्नंद की चक्री। सारंग धन्वा गदाधरः। सारंग धन्वा गदाधरः। शंख बृन्नंद की चक्री सारंग धन्वा गदाधरः। शंख बृन्नंद की चक्री सारंग धन्वा गदाधर। रथांग पाणी रक्षोभ्यः। रथांग पाणी रक्षोभ्यः। रथांग पाणी रक्षोभ्यः। रथांग पाणी रक्षोभ्यः। सर्व प्रहरणायुधः। सर्व प्रहरणायुधः। शंख बृन्नंद की चक्री सारंग धन्वा गदाधरः। शंख बृन्नंद की चक्री सारंग धन्वा गदाधर। रथांग पाणी रक्षोभ्यः सर्व प्रहरणायुधः। रथांग पाणी रक्षोभ्यः सर्व प्रहरणायुधः। सर्व प्रहरणायुध ओम नमः इति। सर्व प्रहरणायुध ओम नमः इति। तो इस प्रकार से हम लोग 20 श्लोक तक 120 श्लोक तक स्वाध्याय कर चुके हैं विष्णु सहस्त्रनाम के। आगे के अंतिम जितने भी और श्लोक बचे हैं 142 तक, तो संपूर्ण श्लोक हम लोग 7वें भाग में अध्ययन करेंगे। तो मुझे विदा दीजिएगा, हम लोगों की भेंट आगे के भाग में होगी। तब तक के लिए जय जय श्री राधे श्याम।